எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம் வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ चतुर्थाष्टके तृतीयोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। प्रयुञ्जते दिवः प्रयुञ्जते प्रयुञ्जते दिवयेति येति ब्रुवाणा ब्रुवाणा मही मही माता माता दोहितुः दुहितुर्बोधयन्ति बोधयन्ति ते बोधयन्ति। आविवासन्ति युवतिः आविवासन्ति त्याविवासन्ति। युवतिर्मनीषा मनीषा पितृभ्यः पितृभ्य आसदहने पितृभ्यैते पितृभ्यः आसदहने स्वदहने जोहुवाना जोहुवानेति जोहुवाना अजिरासस्तदापः तदाप ईयमानाः तदाप इति तदापः ईयमाना आदस्थिवांसाः आदस्थिवांसो अमृतस्य आदस्थिवांस इत्या आदस्थिवांसाः अमृतस्य नाभिं नाभिमिति नाभिम् अनन्तास उरवाः उरवो विश्वताः विश्वतस्येम् सीं परि परिद्यावा पृथिवी द्यावा पृथिवी यन्ति द्यावा पृथिवी इति द्यावा पृथिवी यन्ति पन्थाः पन्था इति पन्थाः उक्षा समुद्रः समुद्रो आरुषः अरुषः सुपर्णः सुपर्णः पूर्वस्य सुपर्ण इति सुपर्णः पूर्वस्य योनिं योनिं पितुः पितुराविवेश आविवेश विवेशेति विवेश। मध्ये दिवः दिवो निहितः निहितः प्रश्नेः निहित इति निहितः प्रश्निरश्मा अश्मावि विचक्रमे चक्रमे रजसः रजसस्पाति पात्यन्तौ अन्तावित्यन्तौ चत्वारः यीं बिभ्रति बिभ्रति क्षेमयन्ताः क्षेमयन्तो दश क्षेमयन्त इति क्षेमयन्ताः दश गर्भम् गर्भम् चरसे चरसे धापयन्ते धापयन्त इति धापयन्ते त्रिधातावः परमाः त्रिधाताव इति त्रिधातावः परमा अस्य अस्य गावाः गावो दिवः दिवश्च हरन्ति चरन्ति परे परे सद्यः सद्यो अन्तान् अन्तानित्यन्तान् इदं वपुः वपुर्निवचनम् निवचनं जनासः निवचनमिति निवचनं जनासश्चरन्ति चरन्ति यत् यन्नद्याः
नद्यस्तस्थुः तस्थुरापाः आपयत्यापाः द्वे यत् द्वे यदि द्वे यदि ईं बिभृतः बिभृतो मातुः मातुरन्ये अन्ये इहेह अन्ये इत्यन्ये इहेह जाते इहेहेतीह इह जाते यम्या जाते इति जाते यम्या आसबन्धो सबन्धो इति स बन्धो वितन्वते तन्वते धिजाः धियो अस्मै अस्मा अपांसि अपांसि वस्त्रा वस्त्रा पुत्राय पुत्राय मातराः मातरो वयन्ति वयन्तीति वयन्ति उपप्रक्षे वृषाणः उपप्रक्षजत्योपप्रक्षे वृषाणो मोदमानाः मोदमाना दिवः दिवस्पथा पथा वध्वाः वध्वो यन्ति यन्त्यच्छ अच्छेत्यच्छ तदस्तु अस्तु मित्रावरुणा मित्रावरुणा तत् तदग्ने अग्नेशं संयोः योरस्मभ्यम् अस्मभ्यमिदम् इदमस्तु अस्तु शस्तम् शस्तमिति शस्तम् अशीमहि गाधम् गाधमुत उत प्रतिष्ठाम् प्रतिष्ठाम् नमः प्रतिष्ठामिति प्रतिष्ठाम् नमो दिवे दिवे बृहते बृहते सदनाय सदनायेति सदनाय कतुप्रियाय ॐ यद्योऽं प्रियाय धाम्ने धाम्ने मनामहे मनामहे स्वक्षत्राय स्वक्षत्राय स्वजातते स्वक्षत्रायेति स्वक्षत्राय स्वजाशसे महे स्वजाशस इति स्वजाशसे महे भजम् भजमिति भजम् आमेन्यस्य रजसः आमेन्यस्येत्या आमेन्यस्य रजसो यत् यदभ्रे अभ्र अपः येत्या अपो वृणाना वृणाना वितनोति वितनोति माजिनी वितनोतीति वितनोति माजिनीति माजिनी ता अत्नद अत्नद वयुनम् वयुनम् वीरवक्षणम् वीरवक्षणम् समान्या वीरवक्षणमिति वीरवक्षणम् समान्या वृतजा वृतजा विश्वम् विश्वमारजाः आरजाः रज इति रजाः अपो अप आचीः अपो इत्यपो अप आचीरपहराः अपारा अप अपे ईजते ईजते प्रपूर्वाभिः पूर्वाभिस्तिरते तिरते देवयोः देवजनाः देवयुरते देवयोः जनयति जनाः आग्रावाभिः ग्रावाभिरहन्येभिः ग्रावाभिरिति ग्रावभिः अहन्येभिरक्तुभिः अक्तुभिर्वरिष्ठम् अक्तुभिरित्यक्तुभिः वरिष्ठम् वज्रम् वज्रपाचिः घर्ति आजीघर्ति जिघर्ति माजिनी माजिनीति माजिनी शतम् वा यस्य प्रचरन् प्रचरन् स्वे प्रचरन्निति प्रचरन् स्वे दमे दमे संवर्तयन्तः संवर्तयन्तो वि संवर्तयन्तजति संवर्तयन्तः वि च वर्तयन् वर्तयन्नः अहेत्यः तामस्य अस्य रीतिम् परशोरीव परशोरीव प्रति परशोरिवेति परशोः इहिव प्रत्यनीकम् अनीकमख्यम् अख्यम् भुजे भुजे अस्य वर्पासः वर्पास इति वर्पासः स चायते यदि पितुमन्तमिव पितुमन्तमिव क्षयम् पितुमन्तमिवेति पितुमन्तम् इव क्षयम् रत्नम् रत्नम् तथाति ददाति भराहूतये भराहूतये विषे भराहूतज इति भराहूतये विष इति विषे स जिह्वजा जिह्वजा चतुरणीकः चतुरणीकरञ्जते चतुरणीक इति चतुरणीकः रञ्जते चारु चारु वसानः वसानो वरुणः वरुणो यदन् यदन्नरिम् अरिमित्यरिम् न तस्य विद्म विद्म पुरुषत्वता पुरुषत्वता वयम् वयम् यताः यतो भगाः भगः सविता सविता दाति दाति वार्यम् वार्यमिति वार्यम्
देवं वाह वो अद्य सवितारमेषे येषे ईशे भगञ्च रत्नं विभजन्तमायोः विभजन्तमिति विभजन्तम् आयोरित्यायोः नरा पुरुभुजा पुरुभुजेति पुरुभुजा वृत्त्यां दिवे दिवे चित् दिवे दिव इति दिवे चिदश्विना सखीयन्निति सखीयन् प्रतिप्रजानम् प्रजातपसुहरस्य प्रजानमिति प्रजानम् असुहरस्य विद्वान् सूक्तैर्देवम् सूक्तैरिति सूक्तैः देवं सवितारम् दुवस्येति तपस्य उपब्रुवीत नमसा विजानन् ज्येष्ठम् ज्येष्ठम् च रत्नं विभजन्तमिति विभजन्तम् आयोरित्यायोः मदत्रयेत्यदत्र दयते वार्याणि पूषा भगो अदितिर्वस्ते उस्र इत्युस्रः इन्द्रो विष्णुर्वरुणो मित्रो अग्निरः आणि भद्रादः जनयन्त दस्मा इति दस्माः तन्नाः नो अनर्वा सविता वरोधम् तत्सिन्धाव इषयन्तो अनुग्मन् उपयत् यद्वोचे अध्वरस्य होता राजस्य श्यामपतयः पताजो वाजः वाजा रत्ना इति वाजरत्नाः प्रये वसुभ्यः वसुभ्य इति वसुभ्यः ईवदानमाः नमोदुः दुर्ये ये मित्रे वरुणे सूक्तवाचः इति सूक्तवाचः अवैदो ये त्वभ्वम् गृणता परीयो दिवःपृथिव्योरवासा दिवः पृथिव्योरिति दिवः पृथिव्योः अवासा मदेमेति मदेम विश्वो देवस्य नेतुर्मर्ताः मर्तो पुरीत सख्यमिति सख्यम् विश्वो राये शुध्यति द्युम्नं वृणीत पुष्यसे इति पुष्यसे ते देवनेतः नेतर्ये ये च चेमान् इमाम् अनुशसे इत्यानुशसे ते राजा ते हि ह्या आप्रचे सचे महि आप्रच इत्याप्रचे सते महि सतथ्यैरिति सतथ्यैः अतो नः न आन्द्रेण नृणतिथीन् अतिथीनताः अतः पत्नीर्दशस्यत तदस्यते आरे विश्वम् पथेष्ठाम् दिशः पथेस्थामिति पथेस्ताम् दिशो योभिः यत्र वह्निरभिहितः अभिहितो दुद्रवत् अभिहित यत्यभिहितः दुद्रवद्रोण्याः पशुरिति पशुः नृमणा वीरपस्त्यः नृमणा इति नृमणाः वीरपस्त्य इति वीरपस्त्यः अर्णा धीरे एव सनिहिता धीरे वेदधीरा इव सनितेति सनिहिता एष ते देवनेतः नेता रथस्पतिः
नेतरिति नेतः रथस्पतिः शम् रथःपतिरिति रथःपतिः शं रजिः रजिरिति रजिः शं राजे राजे शं स्वस्तये स्वस्तया इषस्तुताः इषस्तुतो मनामहे इषस्तुत इति एषः स्तुताः मनामहे देवस्तुताः देवस्तुतो मनामहे देवस्तुत इति देवास्तुताः मनामः यतिः मनामहे अग्ने सुतस्य सुतस्य पीतये पीतये विश्वैः विश्वैरूमेभिः ऊमेभिरागाहि आगाहि गहीतिः गहि देवेभिर्हव्यदातये हव्यदातय इति हव्यदातय रताधीतय आगत रताधीतज यद्रताधीतजः आगत सत्याधर्माणः सत्याधर्माणो अद्धरम् सत्याधर्मान इति सत्यधर्माणः अद्धरमित्यद्धरम् अग्नेः पिबत पिबत जिह्वजा जिह्वजेति जिह्वजा विप्रेभिर्विप्रा विप्रसन्त्य सन्त्य प्रातर्यावाभिः प्रातर्यावाभिरागाहि प्रातर्यावाभिरिति प्रातर्यावाभिः आगाहि गहीतिः गहि देवेभिः सोमः पीतये सोमा पीतये इति सोम पीतये अयं सोमाः सोमश्चमो चमो सुतः चमो इति चमो सुतो मत्रे अमत्रे परे परे सिच्यते सिच्यत इति सिच्यते प्रिय इन्द्राय इन्द्राय वाजवे वाजव इति वाजवे वाजवाजाहि वाजो इति वाजो आयाहि याहि वीतरे वीतरे जुषानः जुषानो हव्यदातये हव्यदातय इति हव्यदातये विवा सुतस्य सुतस्यान्धासः अन्धासो अभिप्रजाः प्रज इति प्रजाः इन्द्रश्च वायवेषां सुतानां पीतिमर्हतः अर्हत इत्यर्हतः तान् जुषेथामरेपसौ अरेपसा अभिप्रजाः प्रज इति प्रजाः सुता इन्द्राय वाजवे वाजवे सोमा आसः सोमा आसो दध्या आशिरः दध्या आशिर इति दधि आशिरः निम्नं नयन्ते यन्ति सिन्धावः सिन्धावोभिः अभिप्रजाः प्रज इति प्रजाः सजोर्विश्वेभिः सजोरिति सजोः विश्वेभिर्देवेभिः देवेभिरश्विभ्याम् अश्विभ्यामुषसा अश्विभ्यामित्यश्वेभ्याम् उषसा सजोः सजोरिति सजोः आयाहि याह्यग्ने अग्ने अत्रिवत् अत्रिवत् सुते अत्रिवदित्यत्रिवत् सुते रहण रणेतिरण सजोर्मित्रावरोहणाभ्याम् सजोरिति सजोः मित्रावरोहणाभ्याम् सजोः सजोः सोमेन सजोरिति सजोः सोमेन विष्णुना विष्णुरेति विष्णुना आयाह्यग्ने अत्रिवत् सुतेरण सजोरादित्यैः सजोरिति सजोः आदित्यैर्वसोभिः वसोभिः सजोः वसोभिरिति वसुभिः सजोरिन्द्रेण सजोरिति सजोः इन्द्रेण वायुना वाजुनेति वाजुना आयाह्यग्ने अत्रिवत्सुतेरहण स्वस्तिनाः नो मिमीतामश्विना अश्विना भगाः भगस्वस्ति स्वस्ति देवी देव्यदेतिः अदेतिरनर्वणाः अनर्वनजत्यानर्वणाः स्वस्ति भूषा पूषा असूरः असूरो दधातु दधातु नः न स्वस्ति स्वस्ति द्यावा पृथिवी द्यावा पृथिवी सुचेतुना द्यावा पृथिवी इति द्यावा पृथिवी सुचेतुनेति सुचेतुना स्वस्तये वायुमुपब्रवामहे ब्रवामहे सोमम् स्वस्ति स्वस्ति भुवानस्य यः यस्पतेः पतिरितिपतेः बृहस्पतिम् सर्वगणम् स्वस्तये सर्वगणमिति सर्वगणम् स्वस्तये स्वस्तया आदित्यासो भवन्तु नः न जतिः नः विश्वे देवानाः नो अद्य स्वस्तये वैश्वानरो वसुरग्निः अग्निः स्वस्तये स्वस्तज इति स्वस्तये देवा आवन्तु
अवन्तृभवः ऋभवः स्वस्तये स्वस्तये स्वस्ति स्वस्तिनाः नो रुद्रः रुद्रः पातु पात्वंहासः अंहासवित्युंहासः स्वस्ति मित्रावरुणा मित्रावरुणा स्वस्ति स्वस्ति पथ्ये पथ्ये रेवते रेवतीति रेवती स्वस्तिनाः न इन्द्राः इन्द्रश्च चाग्निः अग्निश्च च स्वस्ति स्वस्तिनाः नो अदितेः अदिते गृधे गृधेते गृधे स्वस्ति पन्थामनो अनुः चरेम चरेम सूर्याचन्द्रमसा आविव सूर्याचन्द्रमसा आविवेति सूर्याचन्द्रमसौ इव पुनर्ददहत ददताघ्नहत अघ्नहता जानता जानता संगामेमहि गमेमहीति गमेमहि प्रश्यावाश्व श्यावाश्वधृष्णुजा श्यावाश्वेति श्याव अश्व धृष्णुजार्च धृष्णुजेति धृष्णुजा अर्चा मरुद्भिः मरुद्भिर्रक्वाभिः मरुद्भिर्ते मरुद्भिः ऋक्वाभिरित्रक्वाभिः ये अद्रोघम् अद्रोघमानुष्वधम् अनुष्वधम् श्रवाः अनुस्वधमित्यानुस्वधम् श्रवो मदन्ति मदन्ति यज्ञजाः यज्ञजा इति यज्ञजाः ते हि स्थिरस्य शवासः शवासः सखा आयः सन्ति सन्ति धृष्णुजा धृष्णुजेते धृष्णुजा ते यामन्नाधृषद्विनाः आधृषद्विनाः धृषद्विनस्मनाः धृषद्विनजते धृषद्विनाः मना पान्ति पान्ति शश्वातः शश्वात इति शश्वातः ते स्पन्द्रासाः स्पन्द्रासो नोक्षणाः उक्षणोति अतिष्कन्दन्ति स्कन्दन्ति शर्वारीः शर्वारीरिति शर्वारीः मरुतामध अधामहः महो दिवि दिवि क्षमा क्षमा च मन्महे मन्मह यते मन्महे मरुत्सुवः मरुत्स्विते मरुदसु वो दधीमहि दधीमहि स्तोमम् स्तोमै यज्ञम् यज्ञम् च धृष्णुजा धृष्णुजेते धृष्णुजा विश्वे ये मानुषा मानुषा युगा युगा पान्ति पान्ति मर्त्यम् मर्त्यम् ऋषः ऋष इति ऋषः अर्हन्तो ये सुदानावः सुदानावो नराः सुदानावयते सुदानवः नरो असामिषवसः असामिषवस इत्यसामिषवसः प्रयज्ञम् यज्ञम् यज्ञजेभ्यः यज्ञजेभ्यो दिवः दिवो अर्चा मरुद्भ्यः मरुद्भ्यजते मरुद्भ्यः रुक्मैः रुक्मैरायुधा आयुधा युधा नराः नरा ऋष्वाः ऋष्वा ऋष्टिः ऋष्टिरः शिक्षत असक्षतेत्याशिक्षत अन्वेनान् येनान् अह विद्युताः विद्युतो मरुताः विद्युतजते विद्युताः मरुतो जज्झातीरिव जज्झातीरिव भानुः जज्झातीरिवेति जज्झातीः इव भानुरर्थ अर्थत्मना मना दिवः दिवजते दिवः ये वा आवृधन्त वावृधन्त पार्थिवाः ववृधन्ते ते ववृधन्त पार्थिवाये यवुरौ पुरावन्तरिक्षे अन्तरिक्ष येत्या ऋजने एव वा नदीनाम् सधस्थे एव सधस्थजते तधस्थे वामहः महो दिवः दिव इति दिवः शर्धो मारुहुतम् मारुतमुत् उच्छंस शंस सत्यशावसम् सत्यशावसमृद्भासम् सत्यशावसमिति सत्याशावसम् ऋग्भातमित्युग्भासम् उत स्मते ते शुभे शुभे नराः नरः प्रस्पन्द्राः स्पन्द्रायुजत युजतत्मना त्मनेतित्मना उत स्मते ते परुष्ण्यामूर्णाः ऊर्णा आवसत वसत शुन्ध्यवाः शुन्ध्यव इति शुन्ध्यवाः उत पव्या रथानामद्रिम् भिन्दन्त्योजासा ओजसेत्योजासा आपाथयो विपाथयः आपाथय इत्यापाथयः विपाथयोऽन्तस्पथाः विपाथय इति विपाथयः अन्तस्पथा अनुपथाः अन्तःपथाजित्यन्ताः पथाः
अनूपथा इत्यनुपथाः एतेभिर्मह्यम् मह्यन्नामाभिः नामाभिर्यज्ञम् नामाभिर्दिनामभिः यज्ञम् विष्टारः विष्टारवोहते विस्तारयते विस्तारः ओहतजत्यो ओहते अधानराः नरोणि न्योहते ओहतेध अधा नियुताः नियुत ओहते नियुतजते नियुताः ओहतजत्यो ओहते अधा पारावताः पारावता इति चित्रा चित्रारूपाणि रूपाणि दर्श्येति दर्श्य छन्दस्तुभः कुभन्यवाः छन्दस्तुभ इति छन्दः तुभाः कुभन्यव उत्समाकीरिणाः आकीरिणाः कीरिणो नृतुः नृतरितिः नृतुः ते मे केचित् छिन्न न ताजवाः ताजव ऊमाः ऊमा आसन् दृशे दृशद्विषे द्विषयति द्विषे यऋष्वाः ऋष्वा ऋष्टिविद्युतः ऋष्टिविद्युतः कवयाः ऋष्टिविद्युतयुत्यष्टिविद्युतः कवयः सन्ति वेधसाः वेधत इति वेधताः तमृषे ऋषे मारुतम् गणम् नमस्या रमया आगिरा गिरेति गिरा अच्छा ऋषे मारुतम् गणम् दाना मित्रम् न जोषनेति जोषना दिवो वा धृष्णवः ओजसा स्तुता धीभिरीषञ्जत इषञ्जतेति ईषञ्जत नो मन्वान येषाम् देवान् अच्छा न वक्षनेति वक्षना दाना सचेत सूरिभिर्यामश्रुतेभिः सूरिभिः यामश्रुतेभिरञ्जिभिः यामश्रुतेभिरिति यामश्रुतेभिः अञ्जिभिरित्यञ्जिभिः प्रये मे बन्धेशे गाम् बन्धेशयते बन्धु येषे गाम् वोचन्त सूरयः पृष्णिम् वोचन्त मातरपिते मातरम् अधा पितरमिष्मिनम् रुद्रम् वोचन्त शिक्वास इति शिक्वासः सप्त मे सप्त शाकिनः शाकिन एकमेका शता एकामेकेत्येकम् एका शता दहदुः ददरितिः ददुः यमुना आयामधि अधिश्रुतम् उद्राधाः राधो गव्यम् मृजे निराधाः राधो अश्व्यम् मृजे मृजयति मृजे को वेदजानम् येषाम् कः को वा पुरा सुम्नेष्वास मरुतामिति मरुता यद्यो युज्रे किलास्याः अयते किलास्याः एतान् रथेषु तस्तुषः कः शुश्राव कथा जाजुः यजुरिति यजुः कस्मै सस्रुः सुदासे अनु सुदासयते सुदासे अन्वापजाः आपज इलाभिर्वृष्टजाः वृष्टजः सहेति सह ते मे आहुर्ये आययुरुप आयजुरित्या आययुः उपद्युभिः विभिर्मदे मद इति मदे नरो मर्या अरेपसा इमान् पश्यन्निति इति स्तुहे ये अंजिषु ये वाशीषु स्वभानवः स्रक्षो स्वभानव इति स्वभानवः स्रक्षरुक्मेषु खादिष्विति खादिषु श्राजारथेषु धन्वासु
धन्वस्विति धन्वसु युष्माकं स्म स्मारथान् रथान् अनो मुदे मुदे दधे दधे मरुतः मरुतो जीरदानवः जीरदानव इति जीरदानवः वृष्टे द्यावाः द्यावो यतिरिव यतिर्वेति यतेः इव आयं यन्नराः नरः सुदानवः सुदानवो दुदाशुषे सुदानव इति सोदानवः दुदाशुषे दिवः दिवः कोशम् कोशमचुच्यवः अचुच्यवरित्यचुच्यवः हि पर्जन्यम् पर्जन्यम् सृजन्ति सृजन्ति रोदसी रोदसी अनु रोदसी इति रोदसी अनुधन्वहना धन्वहना यन्ति यन्ति वृष्टजाः वृष्टज इति वृष्टजाः प्रदानाः सिन्धवः सिन्धवः क्षोदसा क्षोदसा रजाः रजः प्रदस्रुः सस्रुद्धेनवः धेनवो यथा यथेति यथा स्यन्ना अश्वा आजिव अश्वा आजिवाध्वानः अश्वा आजिवेत्यश्वाः इव अध्वानो विमोचने विमोचने विमोचनजते विमोचने वियत् यद्वर्तन्ते वर्तन्त येन्याः येन्या अयत्येन्याः आयात यात मरुतः मरुतो दिवः दिव आन्तरिक्षात् आन्तरिक्षात् अन्तरिक्षादमात् अमादुत उतेद्युत माव अवस्थात स्थात परावताः परावत युते परावताः मावाः वो रसा रसानिहितभा अनिहितभा कुभा कुभा कृमोः कृमुर्मा मावाः वस्सिन्धुः सिन्धुर्नि निरेरमत् रेरमत् मावाः वः परिष्ठात् स्तात् सरयोः सरयोः पुरेषिणी पुरेषिण्यस्मे अस्मे इत् अस्मे यत्यस्मे यत्सुम्नम् सुम्नमस्तु अस्तु वः वयते वः तं वाः वः शर्धम् रथाणाम् त्वेषम् गणम् मारुतम् नव्यासीनामिति नव्यासीनाम् प्रयन्ति यन्ति वृष्टजाः वृष्टज इति वृष्टजाः शर्धम् वः शर्धमिति शर्धम् येषाम् व्रातम् गणम् गणम् सुषस्तिभिः गणङ्गारपिति गणम् सुषस्तिभिरिति सुषस्तिभिः अनुक्रामेम धेतिभिः धेतिभिः कस्मा अद्य सुजाताय रातहव्याय सुजातायेति सोज्जाताय रातहव्याय रातहव्याजेति रातहव्याय प्रजायोः यजुरिति यजुः यामेन मरुताः मरुत इति मरुताः येन तोकाय तनाजाय धान्यम् बीजम् वहध्वे अक्षीतमित्यक्षीतम् अस्मभ्यम् तद्धत्तन यत् यद्वाह व ईमाहे राधो विश्वायो सौभागम् विश्वायमिति आयो सौभागमिति सौभागम् यामनिदः निदस्थिरः स्वस्तिभिर्हित्वा स्वस्तिभिरिति स्वस्तिभिः हित्वा अरातीरित्यरातीः वृष्ट्वेषम् संयोः योरापाः आपा उस्रिभेषजम् भेषजम् श्यामः मरुतः सहेति सह सुदेवः सामः सुदेवजते सुदेवः समः सति असति सुवीराः सुवीरो नरः सुवीरजति सुवीराः नरो मरुतः सह समर्त्याः मर्त्य इति मर्त्याः इन्द्रायध्वे श्यामते तयदिते स्तुहि भोजान् स्तुवतो अस्य जामानि रणन् गावाः
गावो न यवासे यवास इति यवासे यतः पूर्वाङ्गिव सखेन पूर्वाणि वेति पूर्वाण इव सखीङ्गृणो अनुह्वज वयगिरा गिरा गृणीः कामिनाः कामिन इति कामिनाः प्रशब्दाय मारुताय स्वभानवे स्वभानव इमाम् स्वभानवयति स्वभानवे इमाम् वाचः मनजा पर्वतच्युते इति पर्वताच्युते घर्मस्तुभे दिवः घर्मस्तुभयते घर्मस्तुभे दिवः पृष्ठयज्वहने द्युम्नश्रावसे पृष्ठयज्वानजते पृष्ठयज्वहने द्युम्नश्रावसे महि द्युम्नश्रावसयते द्युम्नश्रावसे महि नृम्णमर्चतेत्यर्चत प्रवाह वो मरुतस्तविषाः तविषा ऊदन्यवाः उदन्यवो वयोवृधाः वयोवृधो अश्वयुजाः वयोवृधयते वयः वृधाः अश्वयुजः परिज्रयः अश्वयुजत्यश्वयुजाः परिज्रय इति परिज्रयः संविद्युता विद्युता दधाति विद्युतेति विद्युता दधाति वाशाति त्रितः स्वरन्ति स्वरन्त्यापाः आपोवना अवना परिज्रयः परिज्रज इति परिज्रजः विद्युन्माहसो नराः विद्युन्माहस इति विद्युन्माहसः नरो अस्मादिद्यवः अस्मादिद्यवो वातत्विषः अस्मादिद्यव इत्यस्मादिद्यवः वातत्विषो मरुताः वातत्विष इति वातत्विषः मरुतः पर्वतच्युताः पर्वतच्युत इति पर्वताच्युताः अब्दजाचीत् अब्दयेत्यब्दया चिन्मुहुः मुहुराह्रादुनीवृताः आह्रादुनीवृताः ह्रादुनीवृतस्तनयादमाः ह्रादुनिवृत इति ह्रादुनीवृताः स्तनजातमारभसाः स्तनयादमा इति स्तनयाद अमाः रभसा उदो ओजसः ओजसजित्युतो ओजसः व्या अक्तोन् रुद्रावि व्यानि अहानि रिक्वसः शिक्वसो वि व्या अन्तरिक्षं वि विरजांसि रजांसि धूतयः धूतय इति धूतयः वियत् यदज्राण अज्रा अजाथ नावायि ये यथापि दुर्गाणि मरुतः दुर्गाणीति दुर्गाणि मरुतो नाह रिष्यथेति रिष्यथ तद्वीर्यम् वः वो मरुतो महित्वनम् महित्वरमिति महित्वरम् दीर्घम् दहतान सूर्यो न योजनमिति योजनम् एतान न यामे अग्रभीतशोचिषः अग्रभीतशोचिषो नश्वताम् अग्रभीतशोचिषित्यग्रभीत शोचिषः अनश्वताम् यत् अनश्वतामित्यनश्वताम् यन्नि यया गिरिमिति गिरिम् अभ्रादिशर्धः शर्धो मरुतो यदर्णसम् मोषाथा वृक्षम् कपनेव वेधसः कपने वेति कपना इव वेधत इति वेधसः स्मानः नो अरमहतिम् सदोषसः सदोषसश्चक्षुरिव सदोषस इति सदोषसः चक्षुरिवयन्तम् चक्षुरिवेति चक्षुः इव यन्तमनो नेषथा सुगमिति सुगम् न सः स जीयते मरुतो न हन्यते न स्रेधति न व्याथते व्यथते न रिष्यतीति रिष्यति नास्य राजाः राज उपादस्यन्ति दस्यन्ति नोदजाः ओदज ऋषिम् वा यम् राजाहनम् वा सुषूदथेति सुषूदथ नियत्वन्तो ग्रामजितो यथा
ग्रामजतजति ग्रामजिताः यथा नराः नरोर्यमणाः अर्यमणो न मरुताः मरुतः कबन्धिनाः कबन्धिनयते कबन्धिनाः पिन्वन्त्युत्सम् उत्संयत् यदिनासाः हिनासो अस्वारन् अस्वारन्वी व्युन्दन्ति उन्दन्ति पृथिवीम् मध्वाः मध्वो अन्धसा अन्धसेत्यन्धसा प्रवत्वादीयम् इयम् पृथिवी मरुद्भ्यः मरुद्भ्यः प्रवत्वहति मरुद्भ्ययते मरुद्भ्यः प्रवत्वातीत्योः द्योर्भवति भवति प्रयद्भ्यः प्रयद्भयति प्रयद्भ्यः प्रवत्वादेः पथ्याः पथ्याः अन्तरिक्ष्याः अन्तरिक्ष्याः प्रवत्वन्तः प्रवत्वन्तः पर्वताः पर्वता जीरदानवः जीरदानवजति जीरदानवः यन्मारुतः मरुतः सभरसः सभरसः स्वर्णरः सभरस इति सभरसः स्वर्णरः सूर्ये स्वर्णर इति स्वः नरः सूर्य उदीते उदीते मदाथ उदीतयत्युदीते मदाथा दिवः दिवो नरः नर इति नरः नवाः वोश्वाः अश्वा अश्रथयन्त श्रथयन्ताः अहसिस्रादः सिस्रादः सद्यः सद्यो अस्य अस्याध्वानः अध्वानः पारम् पारमश्नुथ अश्नुथेत्यश्नुथ हंसे शुभः वरिष्ठजाः रिष्टयः पत्सु पत्सु खादजाः पत्स्विते पत्सु खादजो वक्षस्सु वक्षस्सु रुक्माः वक्षस्विरिवक्षाः सु रुक्मा मारुतः मरुतो रथे रथे शुभाः शुभयति शुभाः अग्निभ्रा आजसो विद्युताः अग्निभ्रा आजस इत्यग्निभ्रा आजसः विद्युतो गभस्त्योः विद्युदयते विद्युताः गभस्त्योः क्षिप्राः क्षिप्राः शीर्षसु शीर्षसु विताताः शेषस्विति शीर्षसु विताता हिरण्ययेः विताता इति वेताताः हिरण्ययेरते हिरण्ययेः तन्नाकम् नाकमर्यः अर्यो अग्रभीतशोचिषम् अग्रभीतशोचिषम् वृषत् अग्रभीतशोचिषमित्यग्रभीतशोचिषम् वृषत्पिप्पहलम् पिप्पालम् मरुतः मरुतो विधूनुथ धूनुथेते धूनुथ समच्यन्त अत्यन्त व्रजनादित्विषन्त अदित्विषन्त यत् यत्स्वरन्ति स्वरन्ति घोषम् घोषम् वितहतम् वितातमृतायवाः वितातमिति वेतहतम् हृदयवयत्रतायवाः युष्मादत्तस्य मरुतः युष्मादत्तस्येति युष्मादत्तस्य मरुतो विचेतसः विचेतसो राजः विचेतस इति विचेतसः राजस्य आम श्यामरथ्याः रथ्यो वयस्वतः वयस्वत इति वयस्वतः नजः यो युच्छाति युच्छाति दिश्याः दिश्यो यथा यथा दिवः दिवो ओस्मे अस्मे रारन्त अस्मे यत्यस्मे रारन्तमरुतः ररन्तेति ररन्त मरुतः सहस्रिणम् सहस्रिणमिति सहस्रिणम् यूयम् रजिम् मारुतः मरुतः स्पार्हवीरम् स्पार्हवीरम् यूयम् स्पार्हवीरमिति स्पार्हवीरम् यूयम् ऋषिमवथ अवथ सामा विप्रमिति साम विप्रम् यूयमरवन्तम् अरवन्तम् भरताय भरताजपादम् वाजय्यूयम् यूयम् दत्थ राजानम् सृष्टिमन्तम् सृष्टिमन्तमिति सृष्टिमन्तम् तद्वाह वो यामि द्रवीणम् सद्य ऊतयः सद्य ऊतयो येन सद्य ऊतय इति सद्यः ऊतयः येनास्वाः स्वार्न न ततनाम नृङ्रभि अभीत्यभि इदं सुमे मे मरुतः मरुतो हर्यता वचाः वचो यस्य तरे एव तरसा शतम् हिमा इति हिमाः प्रयज्यवो मरुताः प्रयज्यव इति प्रयज्यवः
मरुतो भ्रातः दृष्टजः भ्राजादृष्टजो बृहत् भ्राजादृष्टज इति भ्राजात् दृष्टजः बृहद्वजाः वयो दधिरे दधिरे रुक्मवक्षसः रुक्मवक्षस इति रुक्मवक्षसः ईयन्ते अश्वैः अश्वैः सुयमेभिः सुयमेभिराशुभिः सुयमेभिरिति सुयमेभिः आशुभिः शुभम् आशुभिरित्याशुभिः शुभै यातामनु अनुरथाः रथा अवृत्सत अवृत्सतेत्यवृत्सत स्वयन्ताधिध्वे दधिध्वे तवीषीं यथा विद बृहद् बृहन्महान्तः महान्त उर्विजा विराजथ राजथेति राजथ भूतान्तरिक्षम् ममिरे व्योजसा ओजसा शुभै यातामनुरथा अवृत्सत साकम् जाताः स्वभ्वाः साकम् स्वभ्वा अयते स्वभ्वाः साकमुक्षिताः उक्षिता श्रिये चिदाप्रहतरम् प्रतरम् वा वृधुः प्रतरमिति प्रतरम् वा वृधुर्नराः ववृधुरिति ववृधुः नर इति नराः विरोकिनः सूर्यस्येव विरोकिनगिति विरोकिनाः सूर्यस्येव रश्मजाः सूर्यस्येवेति सूर्यस्य इव रश्मयः शुभै यातामनुरथा अवृत्सत आभूषेण्यम् वः आभूषेण्यमित्या आभूषेण्यम् वो मरुतो महित्वनम् दिदृक्षेण्यम् महित्वनमिति महित्वनम् दिदृक्षेण्यम् सूर्यस्येव चक्षणम् सूर्यस्येवेति सूर्यस्य इव चक्षाणमिति चक्षणम् उतो अस्मान् उतो इत्युतो अस्मामृतत्वे दधातन अमृतत्वमित्यामृतत्वे दधातन शुभै यातामनुरथा अवृत्सत ईरयथा मरुतः समुद्रतो यूयम् वृष्टिम् वर्षयथा पुरीषिण इति पुरीषिणः नवाः वो दस्रा उपहदस्यन्ति धेनवाः धेनवः शुभै यातामनुरथा अवृत्सत यदश्वान् धूर्षपृषातीः धूस्विते धूःसो वृषातिरयुग्ध्वम् अयुग्धम् हिरण्यजान् प्रत्यत्कान् हत्काम् अमुग्ध्वमित्यमुग्ध्वम् विश्वा इत्स्पृधाः स्पृधो मरुतो व्यस्यथ शुभै यातामनुरथा अवृत्सत न पर्वता न नद्यो वरन्तवः वो यत्राचिध्वम् अचिध्वम् मरुतो गच्छथेत् यदुतत् ॐ यत्योम् तदिति तत् उतद्यावा पृथिवी द्यावा पृथिवी इति द्यावा पृथिवी याथना परिशुभम् शुभै यातामनुरथा अवृत्सत यत्पूर्व्यम् मरुतो यच्च नूतनम् यदुद्यते वसवो यच्च शस्यते इति शस्यते विश्वस्य तस्य भवथा नवेतसः शुभै यातामनुरथा अवृत्सत विरलदहनः नो मरुतो मा वधिष्ठनास्मभ्यम् शर्मा बहुलम् यन्तनेति यन्तन अधिस्तोत्रस्य सख्यस्य गातन शुभै यातामनुरथा अवृत्सत यूयमस्मान्न नयत वस्यो अच्छानिः निरंहतेभ्यः अंहतेभ्यो मरुतः अंहतेभ्य इत्यंहतेभ्यः मरुतो गृणाना इति गृणानाः
जुषध्वन्नः नो हव्यदादिम् यजत्राः हव्यदादिमिति हव्यदादिम् यजत्रा वयम् स्यामपतः योरयीणाम् अग्ने शद्धन्तपागनम् गनम् पिष्टम् रुक्मेभिरञ्जिभिः अंजुभिरित्यञ्जेभिः विशो अद्य मरुतामव क्वये दिवश्चिद्रोचनादधि यथा आचित् चिन्मन्यासे हृदा तदित् इन्मे मे जग्मुराशसाः आशसजित्याशसाः ये ते नेरिष्ठम् हवानान्यागमन् आगमन्नित्यागमन् तान् वर्ध भीमसन्दृशयते भीमसन्दृशः मेढुष्मातीव पृथिवी मेढुष्मातीवेति मेढुष्माती इव पृथिवी पराहता मरन्त्येति पराहता मरन्त्येति अस्मदा येत्या वृक्षो नवाः वो मरुतः शमीवान् अमाः शमीवानिति शमीवान् अमो दुध्रो गौरीव भीमयोः गौरिवेति गौः इव भीमयुरिते भीमयोः नीजे ये ऋणन्त्योजसा वृथा गावाः गावो न दुर्धुराः दुर्धुरयते दुराः अस्मानञ्जित्स्वर्या अम्पर्वादम् गिरिम् प्रत्यावयन्ति जामाभिः उत्तिष्ठ नूनमेषाम् स्तोमैः समुक्षितानामिति समुक्षितानाम् मरुताम् पुरुतममिति पुरुतमम् अपोर्व्यम् गवाम् सर्गामिव ह्वये सर्गामिवेति सर्गम् इव वज इति ह्वये युङ्ध्वम् ह्यरोषि रथे युङ्ध्वम् रथेषु रोहित इति रोहिताः युङ्ध्वम् हरि अजिरा हरि इति हरि अजिरा धुरिवोढावे बहिष्ठा धुरिवोढावे वोढाव इति वोढावे पुरस्यः वाज्यारुषः अरुषस्तु विश्वनीः तु विश्वनीरिह तु विश्वनिर्ते तु विश्वनीः इह धाय दर्शतः इति दर्शतः मावाः वो यामे एषु मरुतश्चिरम् करत्प्रतम् तम् रथे एषु चोदतेति चोदत रथन् नु मारुतम् वयम् श्रवस्युमाहुवामहे हुवामः इति हुवामहे यस्मिन् तस्थौ सुरनानि बिभ्राति सुरनानीति सुरनानि बिभ्राति सटा मरुत्सु रोदसी मरुत्स्विति मरुत्सु रोदसीति रोदसी तम्बाः शर्धम् रथे शुभम् द्वेषमिति रथे शुभम् द्वेषम् पनस्युमाहुवे हुव इति हुवे यस्मिन् सुजाता सुभगा सुजातेति सुजाता सुभगा महीयते सुभगेति सुभगा महीयते सदा मरुत्सु मरुत्स्विते मरुत्सु मेढुषेति मेढुषे आरुद्रासः रुद्रास इन्द्रावन्तः सजोषासः इन्द्रावन्त इति इन्द्रवन्तः सजोषासो हिरण्यरथाः सजोषास इति सजोषासः हिरण्यरथाः सुविदाय हिरण्यरथा इति हिरण्यरथाः सुविदाय गन्तनेति गन्तना इयं वाह वो अस्मत्प्रति हर्यते मतिस्तृष्णते
तृष्णजेन तृष्णजगति तृष्णजे न दिवः दिव उत्साह उदन्यवे उदन्यवयत्योदन्यवे वाशीमन्तरिष्ट्यमन्ताः वाशीमन्त इति वाशीमन्तः वृष्टिमन्तो मनीषिणाः वृष्टिमन्त इत्यष्टिमन्ताः मनीषिणः सुधन्वानः सुधन्वान इषुमन्तः सुधन्वान इति सुधन्वानः इषुमन्तो निषङ्गिनाः इषुमन्त इति इषुमन्तः निषङ्गिन इति निषङ्गिनाः स्वश्वास्थ स्वश्वा इति सु अश्वाः स्थसुरथाः सुरथाः पृष्टिमातरः सुरथा इति सुरथाः पृष्टिमातरः स्वायुधाः पृष्टिमातर इति पृष्टिमातरः स्वायुधा मरुतः स्वायुधा इति सुआयुधाः मरुतो याथना याथना शुभम् शुभमिति शुभम् धूणुथद्याम् पर्वतान् पर्वतान् दाशुषे दाशुषे वसु वसुनि निवाह गोपना वना जिहते जिहते यामानः यामानो भिजा भिजेति भिजा कोपयाथ पृथिवीम् पृथिवीम् वृष्टिमातरः वृष्टिमातरः शुभे वृष्टिमातर गते वृष्टिमातरः शुभे यत् यदुग्राः उग्राः प्रशातीः प्रशातेरजुग्ध्वम् अयुग्ध्वमित्ययुग्ध्वम् वादत्विषो मरुताः वादत्विष इति वादत्विषः मरुतो वर्षनिर्णितः वर्षनिर्णितो यमा इव वर्षनिर्णितयति वर्षनिर्णितः यमा इव सुसहदृशः यमा इवेति यमाः इव सुसहदृशः सुपेशः सः सुसहदृश इति सुसहदृशः सुपेशः सजति सुपेशः पिशङ्गा अश्वा अरुणाश्वाः पिशङ्गा अश्वा इति पिशङ्ग अश्वाः अरुणाश्वा अरेपसाः अरुणाश्वाजित्यरुण अश्वाः अरेपसः प्रत्वक्षसः प्रत्वक्षसो महिना प्रत्वक्षस इति प्रत्वक्षसः महिना द्यौरिव द्यौरिवोरवाः द्यौरिवेदि द्यौः इव उरवजित्युरवाः पुरुद्रप्सा अञ्जिमन्ताः पुरुद्रप्सा इति पुरुद्रप्साः अञ्जिमन्तः सुदानहवः अञ्जिमन्त इत्यञ्जिमन्ताः सुदानहवस्त्वेषसन्दृढः सुदानवगिति सुदानहवः त्वेषसन्दृशो अनवभ्रराधसः त्वेषसन्दृश इति त्वेषसन्दृशः अनवभ्रराधस इत्यनवभ्रराधसः सुदातासो जनुषा सुदातास इति सुदातासाः जनुषा रुक्मवक्षसः रुक्मवक्षसो दिवः रुक्मवक्षस इति रुक्मवक्षसः दिवो अर्काः अर्का अमृतम् अमृतम् नाम नाम भेजिरे भेजिर इति भेजिरे हृष्टजो वः वो मरुतः मरुतो अंसायोः अंसायोरधि अधिसहाः सह ओजाः ओजो बाह्वोः बाह्वोर्वाः वो बलम् बलम् हितम् हितमिति हितम् नृम्ना शीर्षसु शीर्षस्वायुधा शीर्षस्विति शीर्षसु आयुधा रथेषु रथेषु वः वो विश्वा विश्वा आवः वश्रीः श्रीरधि अधि तनोषु तनोषु पिपिषे पिपिष इति पिपिषे गोमदश्वा आहवत् गोमदति गो महत् अश्वा आवद्रथवत् अश्ववदित्यश्ववत् रथावत् सुवीरम् रथावदिति रथवत् सुवीरम् चन्द्रवहत् सुवीरमिति सुवीरम् चन्द्रवद्राधाः चन्द्रवदिति चन्द्रवहत् राधो मरुतः मरुतो ददा ददानः नजति नः प्रशस्तिन्नः प्रशस्त्यमिति प्रशस्तिम् नः कृणुत कृणुत रुद्रयासः रुद्रयासो भक्षीय भक्षीयवाः वो वासः अवासो दैव्यस्य दैव्यस्येति दैव्यस्य हये नराः नरो मरुहुतः मरुहुतो मृळत मृळता आनः नस्तुवीमघासः तुवीमघासो अमृताः तुभिः मघास इति तुभिः मघासः अमृता रतज्ञाः रतज्ञायत्यरतज्ञाः सत्यश्रुतः कवायः सत्यश्रुत इति सत्यश्रुतः कवायो युवा आनः युवा आनो बृहद्गिरजः बृहद्गिरजो बृहत्
बृहद्गिरज इति बृहत् गिरजः बृहदुक्षमाणाः उक्षमानायित्युक्षमानाः तमो नूनम् ऊङ्गित्यो नूनम् तवीशीमन्तम् तवीशीमन्तमेषाम् तवीशीमन्तमिति तवीशीमन्तम् येषाम् स्तुषे गणम् मारुतम् नव्यासीनामिति नव्यासीनाम् य आश्वस्वा अमहवत् आश्वस्वायत्याशु अश्वाः अमावद्वहन्ते अमावदित्यमवत् वहन्त उतेशिरे ईशिरे अमृतस्य स्वराजाः स्वराजगति स्वराजाः तेषम् गणम् तवसम् खादीहस्तम् ध्वनिव्रतम् खादीहस्तमिति खादिहस्तम् ध्वनिव्रतम् ध्वनिव्रतमिति ध्वनिव्रतम् मायनम् दातीवारमिति दातिवारम् मजो भुवयते मजः भुवाः ये अमीता महित्वा वन्दस्व महित्वेति महित्वा वन्दस्व विप्र तु विराधासः तु विराधासो तु विराधासगिते तु विराधासः नृन् आवाह वो यन्तु उदवाहासाः उदवाहासो अद्य उदवाहासगित्युदवाहासाः अद्य वृष्टिम् ये विश्वे मरुताः मरुतो जुनन्तीति जुनन्ति अजय्यः यो अग्निर्मरुतः मरुतः समिद्ध समिद्ध इति संविद्धः एतम् जुषध्वम् कवयो युवानगति युवानः यूयम् राजानमिर्यम् जनाय बिभ्रदष्टम् दहनजथा बिभ्रदष्टमिति बिभ्रादष्टम् जनयथा यतत्राः युष्मते एति मुष्टिः बाहुजूतः मुष्टिहेति मुष्टिः बाहुजोतो युष्मते बाहुजोतगिति बाहुजोतः युष्मत्सदश्वः सदश्वो मरुतः सदश्व इति सदश्वः मरुतः सुवीरगति सुवीराः अरायिवेत्यराः इव इदचारमाः अचारमा अहे एव प्रप्र अहेवेत्यः इव प्रजायन्ते प्रप्रेति जायन्ते अकावा महोभिरिति महाभिः कृष्णेः पुत्रा उपमासाः उपमासो रभिष्टाः उपमासजित्युपमासाः रभिष्ठाः स्वजा मत्या मरुताः मरुतः सम्मिमिक्षुः मिमिक्षुरिति मिमिक्षुः प्राया आसिष्ट अजा आसिष्ट वृषादेभिरश्वैः अश्वैर्वेणुपविभेः वेणुपविभिर्मरुतः वेणुपविभिरिते वेणुपवेभिः मरुतो रथेभिरिति रथेभिः शोदन्त आपाः आपोरिणते वनान्यव अवोसृजाः उत्सृजो वृषभः क्रन्दतो द्यौरिद्यौः यामन् पृथिवी चिदेषाम् भर्ते एव गर्भम् भर्ते वेति भर्ता इव गर्भम् स्वामित् इच्छवाः शवोधुः धुरितिधुः वातान् ह्यश्वान् धुर्या आयुजुज्रे वर्षम् आयुजुज्रजित्यायुजुज्रे वर्षम् स्वेरम् चक्रिरे रुद्रजा आसगिति रुद्रजा आसः हयेनरो मरोदो मृळदा आणस्तुवीमघासो अमृतारतज्ञाः सत्यश्रुतः कवायो युवानो बृहद्गिरयो बृहदुक्षमानाः प्रवाह वस्फट स्फलक्रन् अक्रन् सुविताय दावनेर्च अर्चा दिवे प्रपृथिव्यै पृथिव्या
ऋतम् भारे भर इति भरे उक्षन्ते अश्वान् अश्वान्तरोषन्ते तरोषन्त आरजाः आरजाः रजो नो अनुस्वम् स्वम् भानुम् श्राधयन्ते श्रधजन्ते अर्णवैः अर्णवैरित्यर्णवैः अमा आदेशाम् येषाम् भियसा भूमिः भूमिरेजति येजति नौर्न न पूर्णा पूर्णा क्षारति क्षरति व्यथिः व्यथिर्यति यतीति यति दूरे दृशो ये दूरे दृशयति दूरे दृशाः ये चितयन्ते चितयन्त एमाभिः एमाभिरन्तः एमाभिरित्येमभिः अन्तर्महे महे विदथे विदथे येतिरे येतिरे नराः नर इति नराः गवामिव श्रियसे गवामिवेति गवामिव श्रियसे शृङ्गम् शृङ्गामुत्तमम् उत्तमम् सूर्याः उत्तममित्युत्तमम् सूर्यो न चक्षुः चक्षुरजासः रजासो विसर्जाने विसर्जानगते विसर्जने हत्या इव सुभ्वाः हत्या इवेत्यत्याः इव सुभ्वा अश्चारावः सुभ्वा अयते सुभ्वाः चारावस्थन स्थनमर्या इव मर्या इव श्रियसे मर्या इवेति मर्याः इव श्रियसे चेतथा चेतथा नरः नर इति नरः को वाह को महान्ति महान्ति महताम् महतामुद उदश्नवत् अश्नवत्कः कस्काव्या काव्या मरुतः मरुतः कः कोह हपौंस्या पौंस्येरिपौंस्या यूयम् ह भूमिम् भूमिम् किरणम् किरणन्न नरेजथा रेजथ प्रजत् यद्भरध्वे भरध्वे सुपिताय सुपिताय दावने दावन इति दावने अश्वा इवेत् अश्वा इवेत्यश्वाः इव इदारुषासाः अरुषासः सबन्धवः सबन्धवः शूराः इव सबन्धव इति सबन्धवः शूराः इव प्रयुधाः शूराः इवेति शूराः इव प्रयुधः प्रयुध इति प्रयुधाः प्रोत उदयुः युधुः युधिरिति युधुः मर्या इव सुवृधाः मर्या इवेति मर्याः इव सुवृधो वावृधुः सुवृध इति सुवृधाः वावृधुर्नराः ववृधुरिति ववृधुः नरः सूर्यस्य चक्षुः चक्षुः प्रभिनन्ति विनन्ति वृष्टिभिः वृष्टिभिरिति वृष्टिभिः ते अज्येष्ठाः अज्येष्ठा अकानिष्ठासः अकानिष्ठास उद्भिदाः उद्भिदो मध्यमासः उद्भिदयुद्भिदाः अमध्यमासो महासा महासा विवा आवृधुः ववृधुरिति ववृधुः सुजातासो जनुषा सुजातासगिति सुजातासाः जनुषा वृष्णिः मातरः वृष्णिः मातरो दिवः वृष्णिः मातर इति वृष्णिः मातरः दिवो मर्याः मर्या आनाः आनाः नो अच्छा जिगातन जिगातनेति जिगातन वयो न ये श्रेणीः श्रेणीः पप्तुः पप्तुरोजसा ओजसान्तान् अन्तान् दिवः दिवो बृहतः बृहतः सानूनः सानूनस्परि परे दिपरे अश्वास येषामुभये उभये यथा विदुः विदुः प्रपर्वहतस्य पर्वहतस्य नभनोन् रहचुच्यवः अचुच्यवरित्यचुच्यवः इमा आधुद्यौः द्यौरदिहितिः अदितिर्वीतये वीतये नः सन्दानुः चित्राः दानुचित्रा उषसाः दानुचित्रा इति दानुचित्राः उषसो यतन्ताम् यतन्तामिति यतन्ताम् आचुच्यवः अचुच्यवर्दिव्यम् दिव्यम् कोशमेते एतर्षे ऋषे रुद्रस्य मरुताः मरुतो गृणानाः गृणाना इति गृणानाः ईळे अग्निम् स्ववासम् नमोभिः स्ववासमिति सुअवहसम् नमोभिरिह
नमोऽभिरिति नमाभिः इह प्रासत्तः प्रसत्तो वि प्रसत्तयति प्रसत्तः विचायत् चयत्कृतम् कृतन्नाः नजतिः नः रथैरिव रथैरिवेति रथैः इव प्रभारे भरे वाजगद्भिः वाजगद्भिः प्रदक्षिणित् वाजजद्भिरिति वाजजद्भिः प्रदक्षिणिन्मरुताम् प्रदक्षिणित् मरुताम् स्तोमम् स्तोमामृध्याम् रथ्यामित्रध्याम् आये ये तस्थुः पृषातीषु श्रुतासु सुखेषु रुद्राः सुखेष्विति सुखेषु रुद्रा मरुताः मरुतो रथेषु रथेष्विति रथेषु मनाचित् चिदुग्राः उग्रा जिहते निवाह वो भिया पृथिवी चिद्रेजते रेजते पर्वतश्चित् चितिः चित् पर्वतश्चित् चिन्महि वृद्धो विभाज दिवश्चित् चित्सानुः रेजत स्वने वाह वजतिः वः यत्क्रीळाथ मरुतरष्ट्यमन्ताः रष्ट्यमन्त आपः इव रष्ट्यमन्तजत्रष्ट्यमन्ताः आपः इव साध्यञ्चः आपः इवेत्यापाः इव साध्यञ्चोधवध्वे धवध्वयते धवध्वे वरा इवेति वराः इव इद्रैवतासाः रैवतासो हिरण्यैरभिस्वधाभिः स्वधाभिस्तन्वाः तन्वः पिपिश्र इति पिपिश्रे श्रिये श्रेयांसस्तपसाः तपसो रथेषु सत्रा महांसि चक्रिरे तनूष्विति तनूषु अज्येष्ठासो अकानिष्ठास एते सम्भ्रातारः भ्रातरो वावृधुः सौभागाय ववृधुरितिः ववृधुः सौभागायेति सौभागाय युवा पिता स्वपाः रुद्रः स्वपा इति सु अपाः रुद्र येषाम् सुदुघा पृश्नीः सुदुघेति सुदुघा पृश्निः सुदिना मरुद्भ्याः सुदिनेति सुदिना मरुद्भ्यजते मरुद्भ्याः यदुत्तमे महरुतः उत्तम इत्युत्तमे मरुतो मध्यमे वायत् यद्वा वापमे अपमे सुभकासः सुभकासो दिवि सुभकासकृतिः सुभकासः दिविष्ठा स्थितिस्था अतो नः नो रुद्राः उत वाणो वस्य अस्याग्ने वित्ताद्धविषाः हविषो यदामेति यजाहम अग्निश्च च यन्मारुतः मरुतो विश्ववेदसो दिवः विश्ववेदसकृते विश्ववेदसः दिवो वहद्ध उत्तरादित्युत्तरात् अधिष्णुभिः स्नुभिः ते मन्दसानाधुनायः धुनायो ऋषादसो वामम् धत्त यजमानाय सुन्वते अग्ने मरुद्भिः शुभजद्भिः मरुद्भिरिते मरुद्भिः शुभजद्भिर्रक्वाभिः शुभजद्भिरिते शुभजद्भिः रक्वाभिः सोमम् रक्वाभिरिद्रक्वाभिः सोमम् पिब मन्दसानः मन्दसानो गानश्रीभिः गणश्रीभिरिते गणश्रीभिः पावकेभिर्विश्वमिन्वेभिः विश्वमिन्वेभिराजुभिः विश्वमिन्वेभिरिते विश्वम् इन्वेभिः आयुभिर्वैश्वानर आयुभिरित्यायुभिः वैश्वानर प्रतिभा केतुना प्रतिवेति प्रतिभा केतुना सजोरिते सजोः केष्ठ सानरः नरश्रेष्ठतमाः श्रेष्ठतमा इति श्रेष्ठतमाः एकः
एक एक आयज एक एक इत्येकः एकः आयजेत्या आयज परमस्याः परावताः परावतयते परावताः क्वावः वोश्वाः अश्वा क्वा अभिशावः अभिशावः कथं शेक शेककथा कथायः यजेति यजा पृष्ठे सदाः सदो नसोः नसोर्यमाः यम इति यमाः जघने चोदाः चोदा येषां विसक्थानि सक्थानि नराः नरो यमुः यमुरिति यमुः पुत्रकृथेन पुत्रकृथ इति पुत्रकृथे न जनायः जनाज इति जनाजः परा वीरासः वीरास एतनमर्या आसः इतनेति ईतन मर्या आसो भद्राजानयः भद्राजानज इति भद्राजानयः अग्नितपो यथा अग्नितपजित्यग्नितपाः यथा सथ असथेत्यसथ सनत्सा साश्व्यम् अश्व्यम् पशुम् पशुमुत उत गव्यम् गव्यम् शतावायम् शतावाजमिति शतावयम् श्यावाश्वस्तुताजजा श्यावाश्वस्तुताजेति श्यावाश्वस्तुताज यादोः दोर्वीराज वीराजो उपबर्बृहत् उपबर्बृहदित्युपबर्बृहत् उत त्वा स्त्री स्त्री शशीईशसि शशीईशसि पुंसः पुंसो भावति भवति वस्यासि वस्यसीति पस्यासि अरे एवत्रादराधसाः अरे एवत्रादित्यदे एवत्रात् राधसदित्याराधसाः विजा या जानाति जानाति जसोरिं विदृश्यन्तम् दृश्यन्तम् विकाविनम् काविनमिति काविनम् देवत्रा कृणुते देवत्रेति देवत्रा कृणुते मनाः मन इति मनाः उरघ घानेमाः नेमो अस्तूतः अस्तूतः पुमाहने पुमाङ् इति ब्रुवे ब्रुवे पणिः पणिरिति पणिः स वैरादेये वैरादेय इति वैरादेये इत्समः सम इति समः उत मे रपत् अरपद्युवतिः युवतिर्मा मन्दुषी ममन्दुषी प्रतिश्यावाय श्यावायः वर्तरिमिति वर्तरिम् विरोहीता रोहीता पुरुमीलाय पुरुमीलाय येमतुः पुरुमीलायेति पुरुमीलाय येमतुर्विप्राय विप्राय दीर्घजाशसे दीर्घजाशस इति दीर्घजाशसे यो मे धेनूनां शतं वैदादश्विः वैदादश्विर्यथा वैदादश्विरिति वैदात् अश्विः यथा ततः दधति ततः तरन्त इव मह्मना तरन्त जिवेति तरन्तः इव मह्मनेति मह्मना ययीं वहन्त आशुभिः आशुभिः पिबन्तः आशुभिरित्याशुभिः पिबन्तो मदिरं मधु मध्यति मधु अत्र श्रवांसि दधिरे दधिर इति दधिरे येषां श्रियाधि अधिरोदासि रोदासि विभ्राजन्ते रोदासि इति रोदासि विभ्राजन्ते रथेषु विभ्राजन्त इति विभ्राजन्ते रथेष्वा येत्य दिवि रुक्म इव रुक्मयीवोपरि रुक्मयिवेति रुक्मः इव उपरीत्युपरि युवासः समारुहतः मारुहतो गणः गणस्त्वेषराथः त्वेषराथो अनेद्यः त्वेषराथगिति त्वेषराथः अनेद्यगित्यनेद्यः शुभं यावा प्रातिष्कुतः शुभं यावेति शुभं यावा अप्रातिष्कुतयत्यप्रातिष्कुतः को वेद वेदनूनम् नूनमे येषां यत्र मदन्ति धूतायः धूताय इति धूतायः ऋतजाता अरेपसाः ऋतजाता इत्यृतजाताः अरेपस इत्यरेपसाः यूयं मर्तं विपन्यवः प्रणेताराः प्रणेतारा इत्था प्रणेतार इति प्रणेताराः इत्थाधिजा
धियेति धिया श्रोता आरो यामाहूतिषु यामाहूतिष्विति यामाहूतिषु तेनाः नो वसूनि काम्या पुरुश्चन्द्राः पुरुश्चन्द्रारीशातसः पुरुचन्द्रा इति पुरुचन्द्राः ऋषातस इति ऋषातसः आयज्ञयासः यज्ञयासो पवृत्तनेति पवृत्तना एतम् मे स्तोमामूर्म्ये ऊर्म्ये दार्भ्याय परावः वहेति वः गिरो देवी रथीरिवेति रथीः इव उत मे वोचतादिति सुतसो मे रथावीदौ सुतसो मगिति सुतासो मे रथावीदामिति रथवीदौ न कामाः कामो अपहवेति वेति मे मजति मे एष क्षेति रथावीदिः रथावीतिर्मघवा रथावीतिरिति रथवीदिः मघवा गोमातीः मघवेति मघवा गोमातीरनो गोमातीरिति गोमातीः अन्वित्यनो पर्वतेष्वपश्रितः अपश्रितयत्यपश्रितः ऋतेन ऋतमपीहितम् ध्रुवम् अपीहितमित्यपिहितम् ध्रुवम् वां सूर्यस्य यत्र विमुचन्त्यश्वान् विमुचन्ते विमुचन्ते अश्वानित्यश्वान् दशशता सह तस्थुः तदेकम् देवानां श्रेष्ठम् पपूषामपश्यमित्यः पश्यम् तत्सु वां मित्रावरुणा महित्वमिति महित्वम् ईर्मा तस्थुषीरहाभिः अहाभिर्दुदुह्रे अहाभिरित्यहभिः दुदुह्र इति दुदुह्रे विश्वाः पिन्वतः स्वसारस्य धेना वामेकाः एकः पविरावहवर्त पवर्तेति पवर्त अधा आरयतम् पृथिवीमुत द्याम् मित्रः राजाना वरुणा महोभिरिति महाभिः वर्धयः तपोषाधीः पिन्वातङ्गाः वृष्टिम् सृजतम् जीरदानो इति जीरदानो आवामश्वास सुयुजो वहन्तो सुयुजयते सुयुजाः वहन्तु यतरश्मजः यतरश्मज इति यतरश्मजः उपायन्तो अर्वागित्यर्वाग् धृतस्य निर्निगनो निर्निगिते निहिनिग अनुः वर्तते उपसिन्धावः प्रतिवि क्षरन्ति क्षरन्ति अनुश्रुतामतिम् वर्धदुर्वीम् बर्हिरिव यजूषा बर्हिरिवेति बर्हिः इव यजूषा रक्षामाणेति रक्षामाना नमस्वन्ता धृतदक्षेति धृतदक्षा अधिगर्ते मित्रासाथे आसाथे वरुणा आसाथे इत्यासाथे वरुणेला आसो इला अस्वन्तः अन्तरित्यन्तः अक्राविहस्ता सुकृते अक्राविहस्तेत्यक्राविहस्ता सुकृते परस्पा सुकृतयति सुकृते परस्पायम् परःपेति परः यन्त्रासा आथे वरुणा त्रासा आथे यदि त्रासा आथे वरुणेला आसु इला अस्वन्तः अन्तरित्यन्तः राजा क्षत्रमहृणीयमाना सहस्रस्थूनम् बिभृतः सहस्रस्थूनमिति सहस्रस्थूनम् बिभृतः सह द्वाविधि हिरण्यनिर्निगजाः
हिरण्यनिर्निगिति हिरण्यनिर्निग् अयो अस्य अस्य स्थूना स्थूनामि विभ्राजते भ्राजते दिवि दिव्या अश्वाजहनीव अश्वाजानीवेत्यश्वाजहनी इव भद्रे क्षेत्रे क्षेत्रे निमिता निमिता तिल्विहिले निमिते तिनिमिहिता तिल्विहिले वा सनेम सनेम मध्वाः मध्वो अधिगर्त्यस्य अधिगर्त्यस्येत्यधिगर्त्यस्य हिरण्यरूपमुषसाः हिरण्यरूपमिति हिरण्यरूपम् उषसो व्युष्टौ व्युष्टावजस्थूनम् व्युष्टाविदिवि उष्टौ अजस्थूनमुदिहिता अजस्थूनमित्यजाः स्थूनम् उदिहिता सूर्यस्य उदितेत्युत इहिता सूर्यस्येति सूर्यस्य आरोहतः रोहथो वरुण वरुणमित्र मित्रगर्तम् गर्तवताः अतश्चक्षाथे चक्षाथे अदितिम् चक्षाथे इति चक्षाथे अदितिम् दितिम् दितिम् च चेति च यद्ब्रह्मिष्ठम् ब्रह्मिष्ठम् नातिविधे अतिविधे सुदानो अतिविधगित्यातिविधे सुदानो अच्छिद्रम् सुदानो इति सुदानो अच्छिद्रम् शर्मा शर्मा भुवनस्य भुवनस्य गोपा गोपेति गोपा तेन नः नो मित्रावरुणौ मित्रावरुणावविष्टम् अविष्टम् सिषा आसन्तः सिषा आसन्तो जिगेवांसाः सिषा आसन्त इति सिषा आसन्तः जिगेवांसस्याम स्यामेति स्याम हरिः ओम् इति चतुर्थाष्टके तृतीयोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ் சமஸ்கிருதம் மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ் சமஸ்கிருதம் தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விஷயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.